मुखे चारुहासं गले गलेरत्नमालां स्वयं मेघवर्णम् तदा दिव्यशस्त्रं प्रियं पीतवस्त्रं धरन्तं मुरारिं भजे वेङ्कटेशम् सदा भीतिहस्तं मुदा जानुपाणिम् लसन्मेखलं रत्नशोभाप्रकाशम् जगत्पादपद्मं महत्पद्मनाभं धरन्तं मुरारिं भजे वेङ्कटेशम् अहो निर्मलं नित्यमाकाशरूपं जगत्कारणं सर्ववेदान्तवेद्यम् विभुं तापसं सच्चिदानन्दरूपं धरन्तं मुरारि भजे वेङ्कटेशम् श्रियाविष्टितं वामपक्षप्रकाशम् सुरैर्वन्दितं ब्रह्मरुद्रस्तुतं तम् शिवं शङ्करम् स्वस्ति निर्वाणरूपम् धरन्तं मुरारि भजे विङ्कटेशम् महायोगसाध्यं परिभ्राजमानं, चिरं विश्वरूपम् सुरेशं महेशम् अहो शान्तरूपं सदा ध्यानगम्यम् धरन्तं मुरारिं भजे वेङ्कटेशम् मत्स्यरूपं तथा कूर्मरूपं महाक्रोडरूपं तथा नारसिंहम् भजे कुक्षरूपं विभुं जामदज्ञं धरन्तं मुरारिं भजे विङ्कटेशम् अहो भुग्धरूपं तथा कल्किरूपं प्रभुं शाश्वतं लोकरक्षामहन्तम् पृथक्काललब्धात्मलीलावतारं धरन्तं मुरारिं भजे वेङ्कटेशम् इति श्रीवेङ्कटेशभुजङ्गम् సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి